ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। श्री शुक उवाच, एवं पुरा धारणयात्मयोनिर्नष्टां स्मृतिं प्रत्यवरुध्य तुष्टात्, यथा ससर्जेदमोघदृष्टिर्यथाप्ययात् प्राग्व्यवसाय बुद्धिः। शाब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थैः, परिभ्रमंस्तत्र न विन्दतेऽर्थान् मायामये वासनयाशयानः। अतः कविर्नाम सुयावदर्थ स्यादप्रमत्तो व्यवसाय बुद्धिः, सिद्धेऽन्यथार्थे नयतेत तत्र परिश्रमं तत्र समीक्षमाणः। सत्यां चितौ किं कशिपोः प्रयासैर्बाहौ स्वसिद्धेह्युपबर्हणैः किम्, सत्यञ्जलौ किं पुरुधान्न पात्र्या दिग्वलकरादौ सति किं दुकूलैः, चिराणि किं पथि न सन्ति दिशन्ति भिक्षां, नैवाङ्घ्रिपापरभृतसरितोऽप्यशुष्यन् वृद्धा गृहा किमजितोऽवतिनोपसन्नान्, कस्माद्भजन्ति कवयोधन दुर्मदान्धान्। एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽथो भगवानन्तहम्, तं निवृतो नियतार्थो भजेत् संसारहेतु परमश्च यत्र, कस्तां त्वनादृत्य परानुचिन्तामृते पशून सतीं नाम युञ्जात्। पश्यञ्जनं पतितं वैतरण्यां स्वकर्मजान् परितापाञ्जुषाणम्, केचित् स्वदेहान्तर्हृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तम्, चतुर्भुजं कञ्जरथाङ्गशङ्ख गदाधरं धारणया स्मरन्ति। प्रसन्नवक्त्रं नलिनायते क्षणं कदम्बकिञ्जलकपिशङ्गवासं, लसन्महारत्नहिरण्मयाङ्गदं स्फुरन्महारत्नकिरीटकुण्डलम्, उन्निद्रहृत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवम्, श्रीलक्ष्मणं कौसुवरत्नकन्धरं ममाम्लानमलक्ष्म्या वनमालयाचितं, विभूषितं मेखलयाङ्गुलीयकैर्महाधनैर्नूपुरकङ्कणाधिभिः, श्रीद्धामलाङ्कुञ्चितनीलकुन्तलैर्विरोच माननहासपेशलम्, अदीनलीलाहसिते क्षणोल्लसत् भ्रूभङ्ग संसूचित भूर्यनुग्रहम्, ईक्षेतचिन्तामयमेनमीश्वरम् यावन्मनोधारणयावतिष्ठते। एकैकशोऽङ्गानि धियानुभावयेत् पादादि यावद्धसितं गदाभृतः, जितं जितं स्थानमपोह्य धारयेत् परं परं शुध्यति धीर्यथा यथा, यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे दष्टरि भक्तियोगः, तावत्स्थवीयः पुरुषस्य रूपं क्रियावसाने प्रयतस्मरेत, स्थिरं सुखं चासनमाश्रितो यतिर्यदा जिहासुरि ममङ्गलोकं, काले च देशे च मनो न सज्जयेत्, प्राणानि यच्छेन्मनसा जितासु मनस्वबुद्ध्यामलया नियम्य
क्षेत्रज्ञ एताम् निनयेत्तमात्मनि आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिर्विरमेत कृत्यात् न यत्र कालो निमिषाम् परः प्रभुः कुतो नु देवा जगताम् य ईशिरे न यत्र सत्त्वम् न रजस्तमश्च न वै विकारो न महान् प्रधानम् परम् पदम् वैष्णवमामनन्ति तद् यन्नेति नेतीत्यतदुत्सी सृक्षवः विसृज्य दौरात्म्यमनन्यसहृदा हृदोपगुह्यार्ह पदम् पदे पदे इत्थम् मुनिस्तु परमेतव्यवस्थितो विज्ञानदृग्वीर्यसुरन्धिताशयः स्वपार्ष्णिना पीड्यबुदम् ततो निलम् स्थानेषु षट्सून्नमये जितक्रमः नाभ्याम् स्थितम् हृद्यधीरोऽप्यतस्मादुदानगत्योरसितम् यनेन् मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलम् शनकैर्नयेत् तस्माद्वोरन्तरमुन्नयेत निरुद्धसप्तायतनोनपेक्षा स्थित्वा मुहूर्तार्धमकुण्ठदृष्टिर्निर्भिद्य मूर्धन् विसृजेत् परम् गतः यदि प्रयास्यन्नृपपारमेष्ठ्यम् वैहाय सानामुत यद्विहारम् अष्टाधिपत्यम् गुणसन्निवाये सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वराणाम् गतिमाहुरन्तर्बहिर्स्त्रिलोक्या पवनान्तरात्मनाम् न कर्मभिस्ताम् गतिमाप्नुवन्ति विद्या तपो योगसमाधिभाजाम् वैश्वानरम् याति विहाय सागतः सुषुम्नया ब्रह्मपथेन शोचिषाम् विधूतकल्कोऽथ हरेरुदस्तात् प्रयाति चक्रम् नृपवैशैषुमारम् तद्विश्वनाभिम् त्वतिवर्त्य विष्णोरणीयसा विरजेनात्मनैकः नमस्कृतम् ब्रह्मविदामुपैति अकल्पायुषो यद्विबुधारमन्ते अथो अनन्तस्य मुखानलेन दन्दह्यमानम् स निरीक्ष विश्वम् निर्याति सिद्धेश्वरजुष्टधिष्ण्यम् यदद्वैपरार्घ्यम् तदुपारमेष्ठ्यम् न यत्र शोको न जरा न मृत्युर्नार्तिर्न चोद्वेगरुते कुतश्चित् यच्चित्ततोदः कृपया निदं विदां दुरन्त दुःख प्रभवानुदर्शनात् ततो विशेषं प्रतिपद्य निर्भय स्तेनात्मनापो नलमूर्तिरत्वरन्न ज्योतिर्मयो वायुमुपेत्य काले वाय्व्यात्मनाखम् बृहदात्मलिङ्गम् घ्राणेन गन्धम् रसनेन वैरसम् रूपम् तु दृष्ट्या श्वसनम् त्वचैव श्रोत्रेण चोपेतनभो गुणत्वम् प्राणेन चाकूतिमुपैति योगी स भूतसूक्ष्मेन्द्रियसन्निकर्षम् मनोमयम् देवमयम् विकार्यम् संसाद्यगत्या सहतेन याति विज्ञानतत्त्वम् गुणसन्निरोधम् तेनात्मनात्मानमुपैति शान्तमानन्दमयोऽवसाने एताम् गतिम् भागवतीम् गतो यः स
वै पुनर्नेह विषज्यतेऽङ्गो एते श्रुतीते नृपवेदगीते त्वयाभिपृष्टे ह सनातने च ये वै पुरा ब्रह्मण आह पृष्ठ आराधितो भगवान् वासुदेवः न ह्यतोऽन्यशिवः पन्थाविशत संसृताविहो वासुदेवे भगवति भक्तियोगो यतो भवेत् भगवान् ब्रह्मकास्नेन त्रिरन्वीक्षमनीषयाम् तदध्यवस्यतः कूटस्थोरतिरात्मन् यतो भवेत् भगवान् सर्वभूतेषु लक्षितस्वात्मना हरिः दृश्यैर्बुद्ध्यादिभिर्द्रष्टा लक्षणैरनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्ति ये भगवत आत्मनः सताम् कथामृतम् श्रवणपुटेषु संमृतम् पुनन्ति ते विषयविदूषिताशयम् व्रजन्ति तच्चरणसरोरुहान्तिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थावर्णनम् नाम द्वितीयोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः।